इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नार। लोकसभायां संसदे राज्य विधानसभासु च महिलानां सहभागित्वं वर्धयितुं त्रिषु प्रमुखेषु विधेयकेषु चर्चा पुनः समारब्धा। येन सर्वकारस्य विपक्षस्य च मध्ये तीक्ष्णं वाक्प्रहारम् आरब्धम्। विपक्षस्य नेता राहुल गान्धी इत्येषः प्रस्तावितस्य संरचनायाः निन्दाम् अकरोत्। येन निर्वाचनस्य परिदृश्यं परिवर्तितुं शक्यते। उपेक्षितानां समुदायानां च हानिः भविष्यति। अध्यक्षः ओम बिर्ला वर्यः सदस्यान् विधि सीमायाम् एव टिप्पण्यादि कर्तुम् उक्तवान्। रक्षामन्त्री राजनाथ सिंहः, संसदीय कार्यमन्त्री किरेन रिजिजुः च गान्धिनः भाषणम् अनुचितम् उक्तवन्तौ। केन्द्रीय मन्त्रिणः एच.डी. कुमारस्वामी, सन्ध्या रे, हेमा मालिनी इत्यादयः भाजपा नेतारः च विधेयकानां समर्थनं कृतवन्तः। तान् महिला सशक्तीकरणार्थं प्रमुखं पदक्षेपम् इति वर्णितवन्तः। कानिमोझी, करुणानिधिः, शशि तरूरः, कल्याण बैनर्जी इत्यादयः विपक्षस्य नेतारः आरक्षणं परिसीमनेन सह योजयितुं तस्य संघीय प्रभावानां विषये च चिन्तां प्रकटितवन्तः। नारी शक्ति वंदना अधिनियमेति नाम्ना प्रसिद्धः संविधानस्य षडाधिक-एकशततमः संशोधनः अधिनियमः 2023 प्रवृत्तः अभवत्। येन लोकसभायां तथा दिल्लीं समेत्य राज्य विधानसभासु महिलानां कृते तृतीयांशः आरक्षणः प्रदत्तः अस्ति। सामाजिक अन्तर्जालीय पटले विविधेषु क्षेत्रेषु महिलानां योगदानं प्रशंसयन् श्री मोदी अवदत् यत् स्त्री शक्तिः सशक्तं भारतं निरूपयति। संसदीय कार्यमन्त्री किरेन रिजिजुः उक्तवान् यत् अस्याः अधिसूचनायाः उद्देश्यं दीर्घकालात् प्रतीक्षितानाम् उपबन्धानां कार्यान्वयनम् अस्ति इति। प्रधानमन्त्रिणा नरेन्द्र मोदिना सर्वान् संसद सदस्यान् नारी शक्ति वन्दनाधिनियम संशोधनस्य समर्थनं कर्तुम् आग्रहः कृतः। तत् महिलानां न्यायप्रतिनिधित्वं सुनिश्चितं कर्तुं महत्वपूर्णं पदम् इति सः अवदत्। सामाजिक माध्यमे लिखिते सन्देशे सः उक्तवान् यत् लक्षोपलक्षाः महिलाः संसदः भावान् निर्णयान् च पश्यन्ति। सः सर्वान् पक्षान् अस्य प्रस्तावस्य पक्षे मतदानं कर्तुम् आहूतवान्। श्री मोदी अवधानं दत्तवान् यत् अस्य संशोधन सम्बद्धानां समाहवानानां निराकरणं कृतम् अस्ति, तथा च देशस्य अर्धजनसङ्ख्यायाः कृते तेषां न्यायप्रतिनिधित्वं सुनिश्चितं कर्तुम् अधुना समयः आगतः। सर्वकारेण उक्तं यत् पश्चिमेष्या स्थित्या सम्बद्धाः बाधायाः सत्सु अपि सम्पूर्णे भारते गृह्य एलपीजी आपूर्तयः स्थिराः एव सन्ति। पेट्रोलियम सचिवः सुजाता शर्मा इत्येषा कथयत् यत् प्रतिदिनं प्रायः 50 लाख सिलिण्डर इत्यस्य वितरणम् अभवत्, तथा च अधिकांशानि आरक्षणानि वितरणानि च अधुना डिजिटलीकृतानि सन्ति। सा अग्रे अवोचत् यत् वाणिज्यिक एलपीजी आपूर्तयः प्रायः 70% यावत् पुनः सम्यक् अभवत्। यत्र ऑटो एलपीजी विक्रयणं वर्धितः, लघु सिलिण्डर इत्यस्य नियमितं वितरणं प्रचलति। विधानसभा निर्वाचनात् प्राक् प्रमुखानि राजनैतिकदलानि पश्चिमबंग राज्ये, तमिलनाडु राज्ये च स्वस्य निर्वाचन प्रचारं द्रुतगत्या कुर्वन्ति। पश्चिमबंग राज्ये तृणमूल कांग्रेस दलस्य वरिष्ठा नेत्री तथा मुख्यमन्त्री ममता बैनर्जी उत्तरबंगस्य कूच बिहार जनपदे च दलस्य प्रत्याशिनः समर्थने जनसभाम् अकरोत्। जनसभां सम्बोधयन्ती सुश्री बैनर्जी अवदत् यत् भाजपा दलं नागरिकाणां कल्याणविषये न चिन्तयति। सा दुर्गापुर कोलकाता नगरयोः सार्वजनिक सभामपि सम्बोधयिष्यति। हरिवंश नारायण सिंहः राज्यसभायाः उपसभापति पदस्य कृते निर्विरोधं तृतीयवारं निर्वाचितः। सदनस्य नेता जेपी नड्डा प्रस्तावम् उपस्थापितवान् यत्
तदा नरेन्द्र मोदी श्री हरिसिंहवर्य हरिवंशस्य अभिनन्दनं कृत्वा उक्तवान् यत् तस्य अनुभवेन सभायाः कार्यप्रवृत्तिः सुदृढः अभवत्। विपक्षस्य नेता मल्लिकार्जुन खर्गे, तिरुचि शिवा, सन्तोष कुमारः इत्यादयः अन्ये सदस्याः अपि शुभाशयाः प्रेषितवन्तौ। हजारीबागे सुरक्षासेनया सह जाते संघर्षे उपक्षेत्र सेनापतिना सहदेव मेहता इत्यनेन सह 4 माओवादिनः मारिताः। महतो इत्यस्य उपरि 15 लक्षरूप्यकाणां पुरस्कारस्य घोषणा आसीत् इति वार्ताः। धन्यवादाः।